श्रीनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। मम नाम हेना मंगल। अहम केन्द्रीय संस्कृत विश्वविद्यालय श्री रणवीर परिसर से शिक्षाशास्त्री द्वितीय सत्रार्धस्य छात्राध्यक्षास्मि। मम अनुक्रमांक भवति 22। अद्य अहम तृतीयपत्रस्य माध्यमिक शिक्षामण्डलानां परीक्षार्थ विविध संविधान विषये किञ्चित् वदामि। माध्यमिक शिक्षामण्डलानि परीक्षार्थं हिताय अनेकानि संविधानि प्रदायन्ति। एतानि संविधानि विद्यार्थिनां अध्ययन सुलभं कुर्वन्ति तथा परीक्षा तनाव न्यूनीकरन्ति। मुख्य संविधानि प्रमुख केन्द्र व्यवस्था समीप परीक्षा केन्द्राणि निर्देशयन्ते येन विद्यार्थिनां सुगमतया गन्तुं शक्नुवन्ति। द्वितीयं भवति प्रवेशपत्र प्रदानं। समये प्रवेशपत्र तथा एडमिट कार्ड दीयते, तेन परीक्षायाः प्रवेश सुलभं भवति। विशेष आवश्यकतायुक्त परीक्षार्थिनां सहाय्यं। दिव्यांगना विद्यार्थिभ्यः लेखकेभ्यः आन्तरिक समयः इत्यादि दत्तं। स्वास्थ्यरक्षा परीक्षाकेन्द्रं जलव्यवस्था प्राथमिक चिकित्सा च उपलभ्यते। नकल निवारण व्यवस्था निष्पक्षतया कक्षानुशासन पर्यवेक्षक CCTV इत्यादीनां व्यवस्था भवन्ति। पञ्चमतः भवति परीक्षाया प्रकाशनं। परिमाणः समये ऑनलाइन पद्धत्याः अपि प्रकाशिताः भवति। पुण्यमूल्याङ्कन सुविधा एतत् इच्छति उत्तरपत्रस्य मूल्याङ्कनं कर्तुं शक्नुवन्ति। ततः परं भवति प्रवेशपत्र प्रदानं। समये प्रवेशपत्र दीयते येन परीक्षाः सुलभं भवति। पुनर्मूल्याङ्कन सुविधा छात्रः इच्छन्ति चेत् उत्तरस्य पुनर्मूल्याङ्कनं कर्तुं शक्नुवन्ति। मॉडल प्रश्नपत्राणि अभ्यासः आदर्श प्रश्नपत्राणि दत्तन्ति। उपसंहार एतानि सर्वाणि संविधानि विद्यार्थिनां हिताय निर्मितानि सन्ति। एभिः सहायः परीक्षाः प्रक्रिया अधिकाः सरलापि निष्पक्षाः भवन्ति।